दा विजयते रामं रमेशं भजे रामेणाभिहत निशाचर चमुः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्लोक यद्यदाचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः तत्तदेवेतरोजनः स यत् प्रमाणं कुरुते सयत्प्रमाणं कुरुते लोकस्तदनुवर्तते सम्यक् बीना राघवन् भगिनी यद्यदाचरति श्रेष्ठः यद्यचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः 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 यद्यत् ओके तत्तदेवेतरोजनः तत्तद्देवतरोजनः तत्तदेवेतरोजनः तत्तद्देवेतरोजनः सयत्प्रमाणं कुरुते लोकस्तदनुवर्तते आम् उत्तमं मोहना भगिनी यद्यदाचरति श्रेष्ठः तत्तदेवेतरोजनः यद्यदाचरति श्रेष्ठः तत्तदेवेतरोजनः यद्यदाचरति श्रेष्ठः तत्तदोवेतरोजनः तत्तदेवेतरोजनः तत्तदेवेतरोजनः तरोजनः वेदरोजनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते सदयत्प्रमाणं कुरुते लोकस्तदनुवर्तते सयत्प्रमाणं कुरुते लोकस्तदनुवर्तते त्रिपि सुरङ्गो भगिनि सयत्प्रमाणं कुरुते लोकस्तदनुवर्तते आम् उत्तमं मालती भगिनी यद्यदाचरति श्रेष्ठः तत्तदेवेतरोजनः स यत् प्रमाणं कुरुते
लोकस्तदनु वर्तते यद्यदाचरति श्रेष्ठः तत्तदेवेतरोजनः सयत् प्रमाणं कुरुते लोकस्तदनु वर्तते उत्तमं वर्षा नमे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन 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 नानवाप्तमवाप्तव्यम् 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 वर्त एव च कर्मणि वर्त एव च कर्मणि वर्त एव च कर्मणि आम् उत्तमम् आशा भगिनी नमे पार्थास्ति कर्तव्यम् आशा भगिनी आशा भगिनी राजलक्ष्मी भगिनी नमस्ते नामे ना சொல்லுமா நீங்க हां சொல்லுங்க ஃபர்ஸ்ட் பாதத்தை சொல்லுங்க नामे पार्थास्ति कर्तव्यम् त्रिषु त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन त्रिषु के लोकेषु किञ्चन इनोर वाटी त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु वन्दे दीर्घम् इल्ल भगिनी ह्रस्वं दा दीर्घम् ओके त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् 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 वर्त एव च कर्मणि वर्त एव च कर्मणि वर्त एव च कर्मणि आम् सम्यक् नमस्ते दिलीप् महोदय नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि आम् उत्तमम् धन्यवादः आम् अदर्स् प्लीज़् डोण्ट् अन्म्यूट् वैल् अदर् पार्टिसिपेण्ट्स् आर् रिसैटिङ्ग् भक्ति नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम्
त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि. आम् उत्तमम्. ए बि जयश्री भगिनी. यदि ह्यहं न वर्तेयम् यदि ह्यहं न वर्तेयम् यदि ह्यहं न वर्तेयम् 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 One more time bagini. यदि ह्यहं न वर्तेयम् जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः मम वर्त्मानु वर्तन्ते मम वर्त्मानु वर्तन्ते मम वर्त्मानु वर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः पार्थ पार्थ उत्तमं भगिनि. स्वर्णलता भगिनि. यदि ह्यहं न वर्तेयम् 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 नो भगिनि ह्य I'm sorry. यदि ह्यहं यः यदि ह्ययं न वर्तेयम् ह्यहं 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 यदि ह्यहं न वर्तेयम् जातु कर्मण्यतन्द्रितः तन्द्रितः मम वर्त्मानु वर्तन्ते मम वर्त्मानु वर्तन्ते मम वर्त्मानु वर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः आम् उत्तमं. राधा भगिनी. यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्त्रितः यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्त्रितः जातु जातु मम वर्त्मानु वर्तन्ते मनुष्याः पार्थ सर्वशः मम वर्त्मानु वर्तन्ते मनुष्याः पार्थ सर्वशः मम वर्त्मानु वर्तन्ते मनुष्याः पार्थ सर्वशः आम् उत्तमं. श्री उमालक्ष्मी भगिनी. यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानु वर्तन्ते मनुष्याः पार्थ सर्वशः. श्री उमालक्ष्मी भगिनी. यदि हयं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानु वर्तन्ते मनुष्यः पार्थ सर्वशः
manusyaf partha sarvashaha. Manusyaf partha sarvashaha. Bagini, I'm not able to hear you that much. Can you come close to the mic? Yeah, yeah. Manusyaf partha sarvashaha. Partha sarvashaha. Manusyaf partha sarvashaha. And the first line, yadi hyaham. Yadi hyaham. Hyaham. Yadi hyaham. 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 Uttam. Hyaham. Samyak. Akila bagini. Utsi de yuri me lokaha. Akila bagini. Harshaprada. Utsi de yuri me lokaha. Utsi de yuri me lokaha. Na kuryam karma chedaham. Na kuryam karma chedaham. Kuryam karma chedaham. Sankarasya cha kartasyam. Sankarasya cha kartasyam. Sankarasya cha kartasyam. Sankarasya. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Upahanyami ma prajaha. Upahanyami ma prajaha. Samyak. Utsidgei. Sitaraman Mahodaya. Utsideyuri me lokaha. Utsideyuri me lokaha. Utsi de yuri me lokaha. Na kuryam karma chedaham. Na kuryam karma chedaham. Na kuryam karma chedaham. Sankarasya cha kartasyam. Sankarasya cha kartasyam. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Upahanyami maaf prajaha. Upahanyami maaf prajaha. Bahu samichina mahodaya. Niti Gupta bagini. Am swagatam. Utsi de yuri me lokaha. Na kuryam karma chedaham. Namo nama bagini. Utsi de yuri me lokaha. Na kuryam karma chedaham. Utsi de yuri me lokaha. Na kuryam karma chedaham. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Samyak. Sujata Latkar bagini. Utsi de yuri me lokaha. Na kuryam karma chedaham. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Utsi de yuri me lokaha. Na kuryam karma chedaham. Sankarasya cha kartasyam. Upahanyami maaf prajaha. Am bhagini, utsi de yuri me lokaha. Utsi de yuri me lokaha.
then nakuryam. Nakuryam karma chedaham. Uttamam. Nupur bagini. Nabuddhi bhedam janayed. Nabuddhi bhedam janayed. 25th slogan vittuduttu. Okay, sorry ma. Saktah karmanya vidvamsaha. Saktah karmanya vidvamsaha. Saktah karmanya vidvamsaha. It is not saktah. It is saktah karmanya. Okay. Saktah karmanya vidvamsaha. Yatha kurvanti bharata. Saktah karmanya. Yatha kurvanti bharata. Yatha kurvanti bharata. Kuryad vidvam stattha saktaha. Kuryad vidvam stattha saktaha. Kuryad vidvam stattha saktaha. Chikishur loka sangraham. Chikishur loka sangraham. Chikishur loka sangraham. Samyak Pramod Mahodaya. Saktah karmanya vidvamsaha. Yatha ku... sorry. Pramod Mahodaya. Pramod Mahodaya. Tejal Bhagini. Saktah karmanya vidvamsah. Saktah karmanya vidvamsah. Yatha kurvanti bharata. Yatha kurvanti bharata. Yatha kurvanti bharata. Kuryad vidvam stattha saktaha. Kuryad vidvam stattha saktaha. Kuryad vidvam stattha saktaha. Chikishur loka sangraham. Chikirshur loka sangraham. Chikirshur loka sangraham. Uttamam bhagini. Vinod Mahodaya. Saktah karmanya vidvamsaha. Yatha kurvanti bharata. Saktah karmanya vidvansah yatha kurvanti bharata. Saktah karmanya vidvansah. Saktah karmanya. Saktah karmanya vidvansah. Vidvansah. Vidvansah yatha kurvanti bharata. Kuryad vidvam stattha saktah. Chikishur loka sangraham. Kuryad vidvam stattha saktah. Chikirshuloka sangraham. Kuryad vidvam stattha saktah. Vidvam stattha.
vidvams tata saktah jikirshu loka sangraham jikirshu loka sangraham jikirshu loka sangraham astu jikirshu namo namah bhagini alag kavita bhagini sakta karmanya vidvamsaha yatha kurvanti bharata kuryat vidvams tatha saktah jikirshur loka sangraham sakta karmanya vidvamsaha yatha kurvanti bharata kuryat vidvams tatha saktah jikirshur Chikirshur loka sangraham. Ah, samyak. Astu, I will say all these five shlokas.